पितृस्तोत्रम्। ब्रह्म उवाच नमो पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्टिने सर्वतीर्थावलोकाय करुणासागराय च नमो सदा सुतोषाय शिवरूपाय ते नमः सदा पराधक्ष्मीने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः सम्भवनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानात्तपोहोमः जपावीयस्य दर्शनम् महागुरस्य गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यम् तस्मै पित्रे नमो नमः इदं स्तोत्रं पितृपूर्ण्यं य पठेत् प्रयतो नरः प्रत्यक्षात्